विरपितो निषेधे नित्येवा अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतो महासंवर्ताग्नि विरचयति नीराजनविधिं चतुष्षष्ट्यातन्त्रै सकलमभिसन्धाय भुवनं स्थितस्तसिद्धि प्रसव परतन्त्रै पशुपति पुनस्त्वन्निर्बन्धा अखिल पुरुषादैक घटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिजम् शिवशक्ति कामः शिथिरधरवीशीतकिरणः स्मरोऽहं सशग्रः कदन्तकरामारकरः अमीनुल्लेखाभिः भजन्ते वर्णास्ते तव जननि नामावयवता स्मरं योनि लक्ष्मीं हृदयमिदमादौ तव मनो विधायैके नित्ये निरवधि महाभोगरसिका भजन्ति त्वं चिन्तामणिकुलनिबद्धाक्षवलया शिवाग्नौ जोगन्तः सुरविकृतधारावृतिशतैः शरीरं तं शम्भो शशिभिरवक्षोरुणयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषि स्वयमुभयसाधारणतया स्थितं सम्बन्धो वां समरसपरानन्दपरयो मनस्त्वं यो